विष्णोपसत्कार भूत भव्या भवत् प्रभो भूतकृद्भूत भुभावतात्मा भुतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञाक्षरैव च योग योग विदां नेता प्रधान पुरुषेश्वरः नारसिंह बभुः श्रीमान् केशव पुरुषोत्तमः सर्वः सर्वः शिवः स्थानो हृदीनिधिवयः सम्भवो भावनवर्ता प्रभवः प्रभुरीश्वरः। स्वयंभू शम्भुरादित्यः पुष्पराक्ष महासुरः अनादिनि धनधाता विधाता धातुरुत्तमः अप्रमेय ऋषिकेशः पद्मनाभो अमर प्रभुः विश्वकर्मा मनुस्तोस्तात्रवीरः स्थवीरो ध्रुवः अग्रयः शाश्वतः कृष्ण लोहिताख्यः प्रदर्दनः प्रभुतस्त्रीककुधान पवित्रं मङ्गलं परं प्रभुतस्त्रीककुधाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भ भूगर्भ माधव मधुसूदनः ईश्वरो विक्रमी धन्य मेधावी विक्रमः क्रमः अनुत्तमो दुरार्धसः कृतज्ञः कुधिरात्ममान् सुरेशः शरणं सर्वमीश्वरेतः प्रजाभवः कः संवत्सरो व्याल्यः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधुरच्युतः वृषाकपिरमेयात्मा सर्वजोगविनिः सुतः वसुर्वसो मनः सत्यः सन्मात्मा सवितः समः अमघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः अवरुद्र बहुशिरावभ्रो विश्वजोनिः स्वदेश्रवः अमृतः शाश्वतः स्थाणो वरारोह महातमः सर्वगः सर्वविभानु विश्वक्सेनो जनार्दनः वेदो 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 व्यङ्गो वेदाङ्गो वेदविद् कविः लोकाध्यक्षः सुराध्यक्षो धर्मदक्ष कृताकृतः चतुरात्मा चतुर्बृह चतुर्द्रष्टु चतुर्भुजः भ्राजिष्णो भुजनं भोक्ता सहिष्ठो जगदादजः अनघो विजयो जेता विश्वजनेः पुनर्वसुः उपेन्द्र वामनः प्राणस्वरमोह श्रुतिरोर्जितः अजिन्द्रः सङ्ग्रहो सर्गो धुरात्मा नियमोजमः वेद्यो वेदिः सदा जोगी विरह माधवो मधुः अतीन्द्रियो महामायो महासहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महाद्युतिः अनिर्देश वपुः श्रीमान् अमयात्मा महादिधृक् महेश्वास महेर्भर्ता निवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाङ्मतिः मरीचिद्धवनः सोऽहंसः सुवर्णभुजगोत्तमः हिरण्यनाम सुतवाः पद्मनाम प्रजापतिः अमृतोः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मसनः शास्त्रा विश्रुतात्मा सुरार्यः अजो दुर्मसनः शास्त्रा विश्रुतात्मा सुरार्यः गुरु गुरुत्तमो धाम सत्यः सत्य पराक्रमः निमेष निमेषः स्रग्गे वाचस्पतिरुधारतिः अग्राणि ग्रामणि श्रेमान्ययोनेता समीरणः सहस्रमूर्धविश्वात्मा सहस्राक्ष सहस्रपात् अवर्तन निर्वृतात्मा संवृतः संभ्रमर्दनः अह संवर्धको वह्निरनिलो धरणीधरः सुप्रसादः प्रवसन्मात्मा विश्वधृग्विश्वभुग्विभुः सत्कर्ता सत्कृत्वः साधु जन्मो नारायण नरः असंशय प्रियात्मा विशिष्टः शिष्टगोचरेः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभः विष्णु वृषपर्वा वृषद्धरः वर्धन वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजदुर्धर भाग्यमे महेन्द्र वसुधा वसुः नेकरूप बृहद्रुपः शिविवेश्वरः प्रकाशनः ओजस्तेजः प्रकाशात्मा प्रतापनः रुद्रः स्पष्टाक्षर मन्त्र चन्द्र सुरभस्कराद्युतिः अमृतं सोद्भव भानुः सप्तबिन्दु सुरेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमः भव्य भवर्नाथः पवनः पावनरणः कामोः कामप्रदः कान्तः कामः कामप्रदः प्रभुः युगादिग्जुगावर्तो नेकुमायो महासनः अदृश्य व्यक्तरूपस्य सहस्रचिदनन्तिरित् इष्टवेष्टितस्तशिष्टस्तः शिखण्डेन सव्रतः क्रुधः क्रुधः कर्तकर्ता विश्वबाहुर्मयधरः अच्युतः प्रथितः प्राणः प्राणद्ववासवन्नजः अवाङ्निधिरधिष्ठान न प्रवदः प्रतिष्ठितः स्कन्दोः स्कन्दधर ध्वज भरदो वायुवाहनः वासुदेव बृहद भानु राधिदेवः पुरन्दरः। अशोकस्तारुणस्तारः सुरः सौरीजनेश्वरः अनुकूलः सदावर्तः पद्मे पद्म निवेक्षणः पद्म अरविन्दाक्ष पद्मनाभ अरविन्दाक्षः पद्मगर्भ शरीरभृत् महदेर्धव्रधात्मा महात्स गरुडध्वजः अतुलः सर्वभीमः समजव्यहविर्हरिः सर्वलक्षणलक्षणलक्ष्यवान् समिदेञ्जयः भिक्षरोहे रोहितर्मार्गो हिरोद्धामधरः सः महीधरो महाभागो मेघवा द्विदासरः उद्भवः शोभाण देवः श्रीगर्भ परमेश्वरः कारणं करणं कर्ता विकर्ता गुणगृहः व्यवसाय व्यवस्थानः संस्थानः स्थानो ध्रुवः परर्धिः परमस्पष्टः तुष्टः पुष्टः सुवेक्षणः राम विराम विरक्तो मार्गो नयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्म धर्म विदोत्तमः वैकुण्ठः पुरतः प्राणः प्राणदः प्रणवः बृहो हिरण्यगर्भः शत्रुघ्न व्याप्त वायोरदशगः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः तावरताणः प्रमाणं विदमव्यः अर्थो अनर्थो महाकाशो महाभागो महाधनः अनिर्भिन्नः स्तवेष्टः अभ्योधर्माजुप महामुखः नक्षत्र निमे नक्षत्रे क्षमः श्यामः समीहनः यज्ञ इज्ज महिजश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञ ज्ञानमूर्तमत् सुव्रतः सुखमः सूक्ष्मः सुखवसः सुखदः सुहृत् मनोहरजित क्रोध विरवाहुरविदारणः स्वविनः स्वव्यस व्यापे नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सरे रत्नगर्भधरेश्वरः धर्मको धर्मे सदसद्धर्मक्षरः अभिज्ञाता सहस्रांशो विधाता कृतलक्षणः भवस्तिनभिः सत्त्वस्तभिः सिंहभूत महेश्वरः आदिदेव महादेव देवेश देव गुरुः उतार गोपते गुप्ता ज्ञानगम्य पुरात्तरः हरिराभूत भक्त तपेश्वर भूरिदक्षणः समपमृतमः सोमः पुरजिते पुरुषोत्तमः विनयो जय सत्य सन्धो दासः सत्त्वतां जीव विनयता साक्षी मुकुन्द अमित विक्रमः अम्बनिधिरनन्तात्मा महोदधि सन्तकः अजर्महार्हः स्वभाव जितामिद्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञमेदिनिपतिः त्रिपद त्रिदशाध्यक्षो महाशृङ्गः कृतान्तको परावराह गोविन्दः सुसेनः कनकाङ्गदे गुह्य गाभिर्गहनो भूतचक्र गदाधरः वेदः सङ्गजितः कृष्णः क्रीडसङ्कर्षणच्युतः वरुण वारुणवृक्षः पुष्पराक्षो महात्मनः भगवान् भगवानन्दी हनुमानिहरायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्जगता आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः। ईश्वरे स्पीड पढ़ले आहुरी शीघ्र हेब। सुधन्वाखण्ड परस्तो धारणरविना प्रदः दिवस्रत् सर्वदृग व्यास वाचस्पति रजनिदः त्रिसाम सामगः साम निर्वाणं भेषजं घिस अन्यास कृष्णमः शान्तो निष्ठा शान्तिः परायण भवाङ्गः सन्तिदः स्रष्टा कुमुदः कुवलेशयः गोहित गोपति गोप्ता वृषभाक्ष वृषप्रियः अनिर्वर्ति निर्वृतात्मा संक्षेप्त क्षेमकृशिवः हिवस्वक्षः श्रीवासः श्रीमतिः श्रीमताम्बरः श्रीधः श्रीसः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकाश्रयाश्रयः चक्षुः सङ्गः सदानन्दो निर्ज्योति गणेश्वरः विदितात्मा भेदयात्मा सत्कीर्ति छिन्न संशयः उदीर्णः सर्वदा चक्षुर्निशः शाश्वतः शाश्वतस्थिरः भूषय भूषण भूर्ति सुगुणासनः भूषय भूषण भूर्ति विशोकः सुगुणासनः अर्थे स्वानचितः कुम्भ विशुद्धात्मा विशोधनः अनिरुद्ध प्रतिरथः प्रद्युम्नामितविक्रमः कालनिविनिहावीरः सौरेश्वरः जनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशः हरिः कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्देश्यः विष्णुभिरनन्त धनञ्जयः ब्रह्मण्य ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद ब्रह्मण ब्रह्मे ब्रह्मज्ञ ब्राह्मण प्रियः महाक्रम महाकर्म महातेज महारगः महाक्रतु महाजज्ञ महाजज्ञ महाहविः स्तव्यः स्तव प्रियः स्तोत्रं स्तुतिरोद्धारण प्रियः पूर्णपुरोहितः पुण्यः पुण्यकीर्तिरनामयः मनर्जवर्तिसगरो वसुरेता वसुप्रदः वसुप्रद वासुदेव वसु वसु मनाहविः सद्गतिः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सुरसेनो जदुश्रेष्ठः सन्निवासः सुजामुनः भूतवासो वासुदेवः सर्वानुसूलिनयोन्नलः भूतवासो वासुदेवः सर्वासुनिलयो नलः दर्पोहा दर्पदो दुर्धरथा अपराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्ति नमूर्तिमान् अनेकमूर्तिरव्यक्तः सदमूर्ति सदाननः एकनेकः स्वः किं जगत्पदमनुत्तमः लोकबन्धु लोकमाधव लोकबन्धु लोकनाथ माधव भक्तवत्सलः सुवर्ण वर्ण हेमाङ्गो वनङ्गा चन्दनाङ्गदी विरहा विषम शून्य घृताशिरसलसलः मानि मानद मान्य लोकस्वामी तिलकध्रु सुमेधा मेधधन्य सत्यमेधाधरः धरः केजलुप्तानुतेः धरः सर्वसप्राहुताम्बरः निग्रह निग्रह विग्रह नैकसुलिङ्ग गदाग्रह चतुर्मूर्ति चतुर्वायु चतुर्मूर्ति चतुर्गतिः चतुर्मूर्ति चतुर्बाहु चतुर्गुह्य चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद वेदे कप समावर्त निवृत्तात्मा दुर्जय दुरतिक्रमः दुर्लभ दुर्गम दुर्ग दुरवा सुदारहः दुर्लभ दुर्गम दुर्ग दुरावास दुरारिहः शुभाङ्गो लोकसारङ्गः सुदन्तो स्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतजवः उद्भव सुन्दरः सुन्दर रत्नाभव सुलोचनः अर्कवाजसनः शृङ्गे जयन्त सर्वविजयी सुवर्णबिन्दुरक्षभ्यः सर्ववागी सुरेश्वरः महारथो महावर्त महाभूत महानिधिः कुमुदः कुन्दरः कण्डः पर्जन्य पर्जना कुमुन्दः कुन्दरः कुन्दः पर्जन्यः पावननिरः अमृतांशो अमृतः वपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजी शत्रुतापनः निग्रोधो दुम्बरो अश्वत्थचारुरात्र निसुन्दरः सहस्रांशि सप्तदेवः सप्तैधाः सप्तवाहनः अमूर्तेरनघोचिन्त्य अभयकृतभयवासनः अनुगृहस्कुशस्तुला गुणभिर्ने गुणावहन् अधृता स्वाधृसः श्वासः प्रगवंशवंशवर्धनः भारभृत्कथितो जोगे जोगे सः सर्वकामदः आश्रमः श्रवणः श्यामः सुवर्णो वैवाहनः धनुर्धरो धनुर्वेद दण्डो दमो हिताधवः अपराजितः सर्वसहो नियन्ता नियमजवः सत्यवान् सत्येकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रिय प्रियकृते प्रीतिवर्धनः विहाय सवतिर्ज्योतिः सुरुचि हृदभो विभुः रविविरोचनः सूर्यः सविता रविलोचनः अनन्त हृदभुक्तः सुखदा नैकजग्रजः अनिर्विण्णः सदा वर्षे लोकाधीष्टा नवद्बुधः सनातनतमः कपिलः कपिलप्रियः स्वस्तिदः स्वस्तिगो स्वस्ति स्वस्तिभृ स्वस्तिदक्षिणः अरौद्रः कुण्डलिचक्रे विक्रमयोजितशासनः शब्दातिगः शब्दसः शिशिरतरहरेकरः अग्रुरः पेशणः दक्षः शरणम्बरः अरौद्रः कुण्डलिचक्रे विक्रमयोजितशासनः।